नमस्ते रुद्ररूपभ्याय तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रो प्रचोदयात्। ॐ ईशान्य सर्वविद्यान ईश्वर सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्म शिवो मे अस्तु सदा शिवम्। हर ॐ यद्वक्त्रे सम्परकाल परमानन्द सम्भवं तस्मै चरणाब्जाय पाद्यं समर्पयामि। श्रीगुरुवे नमः। ॐ तापत्रं दिव्यं परमानन्दलक्षणं तापत्राय विमोक्षाय तावर्ग्ये श्रीगुरुवे नमः समर्पयामि। वेदानमपि वेदाय देवानं देवतात्मने नमः। महाचमन्यं श्रीगुरुवे नमाचमन्यं समर्पयामि। मधोवातरुताय मधोक्षरन्ति सिन्धव माधुर्न सन्तोषधिं मधुनक्तमुतोषसुं मधुमातिं रजं मधुं धूरस्तनपीतं मधुमान्यवनस्तिर्मधुं ममस्तु सूर्यायं माधर्गभवन्तु नः। श्रीगुरुवे नमः। मधुपर्कं स्नापयामि। हर ॐ अप्ययश्वसमीतुति विश्वतः सोमं वृष्टियं भव वाचश्च सङ्गतिं। श्रीगुरुवे नमः। महां क्षीरेण स्नापयामि। दधिकावनम् आकरीशं धिष्णरस्पिजवसवाजिनं सुरभीनमुखाकरत्रणम् आयुं सितारितं महाश्रीगुरुवे नमः दत्तं स्नापयामि। शुक्रमसि ज्योतिरसि तेजोऽसि देवो वत्सवितातेन छिद्रेण पवित्रेण वसो सयरस्य रश्मधिं। श्रीगुरुवे नमः घृतेन स्नापयामि। हर ॐ सर्वकालशयनाय परिपूर्णसुखात्मने नमः। मधुपर्कं मधुस्नापयामि। स्वादुभवस्य दिव्याय जन्मनि स्वादुरिन्द्राय सोमिते नामिं स्वादुमित्राय वनाय वायुवे बृहस्पते नमः। श्रीगुरुवे नमः शर्करं स्नापयामि। ॐ श्रीगुरुवे नमः महाशुद्धोदकेन स्नापयामि। भस्माज्योतिस्वरूपाय तेजस्याय नमः। श्रीगुरुवे नमः भस्मं धारयामि। महागन्धद्वारदुरदर्शाय नित्याय पुष्टं करिषीणम् ईश्वर्यं सर्वभूतां ताम्यं पवि। श्रीगुरुवे नमः परिमलं गन्धं धारयामि। कुङ्कुमं काञ्चनं दिव्यं कामिन्यं कामसम्भवं कुङ्कुमिनाच्युतशम्भो शान्तिं प्रेक्षयामि। श्रीगुरुवे नमः कुङ्कुम धारयामि। आयनिके पर्यणिं दुर्वान्तं पुष्पाणि महारथश्चाय पूर्णकाणिं समुद्रश्च ग्रहैमे गुरुवे नमः क्षतं धारयामि। त्रिदलं त्रिगुणकारं त्रिनेत्रं च त्रियायं पापसंहारम् एकबिल्वं शिवार्पणं। श्रीगुरुवे नमः पुष्पाञ्जलि धारयामि। दीपां पुष्पवेद पुष्पार्भं प्रशर्वावशर्मं भवत्यन्द्रमाभम् अपं पुष्प पुष्पवान् प्रशर्वापशर्मा भवति। श्रीगुरुवे नमः पुष्पं धारयामि। महाधूरसि धूर्वधूर्वन्तु धूर्वान्त्वं ईयास्मान् धूर्वतीतं धूर्वायुं धूर्वां। श्रीगुरुवे नमः धूपं दर्शयामि। ॐ महाकुमारस्तं तिरातरं वन्दमानं प्रतीनां नामरुद्रपयोन्तं भूरिधातारं सत्तृतीयं गृणीस्तो तस्मै जान तस्मै नमः। श्रीगुरुवे नमः दीपं दर्शयामि। हर ॐ श्रीगुरुवे नमः मागमातन्तो। महानैवेद्यं समर्पयामि। नैवेद्यन्ते पानीयं समर्पयामि। पूरचूर्णसंयुक्ताय ताम्रं समर्पयामि। ताम्रं चाय हिरण्याय महारूपेण। हिरण्यसुन्द्रकां नपायं ततो हिरण्यवर्ण हिरण्यातं यो नेन्नीपद्यरण्यदस्तन्यस्मै श्रीगुरुवे नमः। सुवर्ण दक्षिणं समर्पयामि। दक्षिणं चाय शिरसाष्टाङ्ग नमस्कारं करोमि। प्रकृष्टाय पापनाशाय प्रकृष्टफलसिद्धै प्रदक्षिणं करोमि। प्रसिद्ध परमेश्वर श्रीरुद्राय नमः। प्रदक्षिणं समर्पयामि। नमस्कारं समर्पयामि। श्री गुरुवे महागुरुवे जया गुरुवे कृपा गुरुवे मद्गुरुवे शिवानव विद्या गुरुवे प्रसादि गुरुवे तेजो गुरुवे गुरुवे नमस्कारं करोमि। महां कर्पूरगमनं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानीं चैतन्यमां कर्पूरदीपं निराजयामि। ॐ श्री गुरुवे नमः। समर्पयामि। नमस्कारं करोमि। वागृद्ध संतृप्ता वागृत्ता प्रतिपत्तये जगदपितरौ वन्दे पार्वती परमेश्वरम्। यज्ञेन यज्ञविजन्तु देवस्तानि धर्माणि पुण्यासं तीहनाकमहिमानं स्वतन्त्र।